सर्वरेण्यमर्घो देवस्य धीमहि धियो यो नः प्रचोदयात् सावित्रीमूर्तिम् अर्घ्यं समर्पयामः। ॐ त्रीणिपदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् द्विवारं पादयो पाद्यं समर्पया आपः पुनन्त पृथिवीं पोतापनाथमां पुनन्त ब्रह्मणस्पति ब्रह्मपोतापनाथमां त्रिवारमुखे आचमनीं समर्पयात् विष्णोः परमं पदकं सदा पश्यन्ति सूर्याः दिवेव चक्षुरा ततं तुलसिकाष्ठेन दन्तधावनं कृत्या ओं नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ओं नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। विष्णुगायत्र्याः मुखं प्रक्षाल्य ओं स्वामिनः प्रीत्यर्थं कलन्तिकातीर्थेन परिषिच्य इति पुरुषसूक्तेन स्वामिनः पादुकेन स्नानं परिकल्पयामि। शालग्राममूर्तेन स्नानं परिकल्पयामि। ओं तस्संयोरावृणीमहे गातुं यज्ञाय गातुं विज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं च गातुभेषजं शन्नो अस्तु ध्रुवदे संजुतुष्पदे। ॐ शान्तिः शान्तिः शान्तिः। ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वता वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष ये वेदगुं सर्वं यद्भूतं यश्च भव्यं उतामृतत्वस्येषानः यदन्नेन तिरोहति एतावानस्य महिमा अतोऽध्यायाकुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदयेत्पुरुषः पादोऽस्येह भवात् पुनः ततः विश्वं व्यक्रामत् सहस्रानशने अभि तस्माद् विराडजायत विराजो अधिपूरुषः स जातोऽत्यरिच्यत पश्चाद्भूमिमदोपरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाद्यं ग्रीष्म यद्भः शरद्दविः सप्तास्यासन् परिदयः त्रिसपुपम् अश्विनौ व्याप्तम् इष्टं मनिषाणाम् अमं मनिषाणां सर्वं मनिषाणां तस्संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं च गातुभेषजं शन्नो अस्तु ध्रुपदे संचतुष्पदे। ॐ शान्तिः शान्तिः शान्तिः। एतं परमं पवित्रं प्रजापतेरसहजं प्रस्ताद् आयुष्यमग्रं प्रतिमञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः यज्ञोपवीतं समर्पयामि। गन्धद्वारां दुरादर्शां नित्यपुष्ठां गणेशनीं ईश्वरीगुं सर्वभूतानां तामिहोपक्वये स्त्रियं दिव्यपरिमलचन्दनं समर्पयामि। आयनेते परायणे दुर्वा आरोहन्त पुष्पिणीः हृदाश्च पुण्डरीकानि समुद्रश्च गृहाय मे हरिद्रचूर्णं समर्पयामि। ॐ हिरण्यवर्णां हरिणीं सुवर्णरतस्वजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह इति परिमलकुङ्कुमानि समर्पयामि। पुष्पैः पूजयामि। ॐ केशवाय नमः। ॐ नारायणाय नमः। ॐ माधवाय नमः। ॐ गोविन्दाय नमः। ॐ विष्णव्ये नमः। ॐ मधुसूदनाय नमः। ॐ त्रिविक्रमाय नमः। ॐ वामनाय नमः। ॐ श्रीधराय नमः। ॐ ऋषिकेशाय नमः। ॐ पद्मनाभाय नमः। ॐ दामोदराय नमः। ॐ सङ्कर्षणाय नमः। ॐ वासुदेवाय नमः। ॐ प्रद्युम्नाय नमः। ॐ अनिरुद्धाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ मदोक्षजाय नमः। ॐ नारसिंहाय नमः। ॐ अच्युताय नमः। ॐ जनार्दनाय नमः। ॐ उपेन्द्राय नमः। ॐ हरये नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रिये नमः। श्री आञ्जनेयस्वामिने नमः। अष्टोत्तरतरावपूजां च करिष्ये। श्रीमर्कट
मर्कटाय दान्ताय शान्ताय प्रसन्नात्मने शतकण्ठमदापहृते नमः सर्वयज्ञाधिपाय नमः ॐ विद्युने नमः ॐ जरामरणवर्जिताय नमः ॐ विभीषर्वधिष्ठात्रे नमः ॐ सर्वापगुणवर्जिताय नमः ॐ परमात्मने नमः